नमांसि सुहृदः। अद्य तृतीयपाठे ग्रन्थः प्रारभ्यते। तिङन्तपदसिद्ध्यर्थम् उपक्रम्यते ग्रन्थकारेण। उच्यते तत्रादौ दशलकाराः प्रदर्श्यन्ते। तत्र अर्थात तृतीयाध्यायवर्तिषु प्रत्ययेषु आदौ प्रारंभे अस्माभिः भट्टोजी दीक्षित महोदयैः दशलकाराः प्रदर्श्यन्ते। ते च लकाराः सन्ति लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ्। एते दश संख्यायां लकाराः सन्ति। येषु पंचमो लकारश्छन्दो मात्र गोचरः। पंचमः लकारः वर्तते लेट् लकारः। अस्य लकारस्य प्रयोगो लोके न भवति किन्तु वेदे एव भवति। अन्ये सर्वे लकाराः उभयत्र प्रयुज्यन्ते, लोकेपि वेदेपि, परन्तु लेटो लकारस्य प्रयोगः केवलं वेदे एव भवति। अतः अस्य लकारस्य रूपाणि उत्तरार्धप्रकरणे यानि तिङन्तेषु भ्वादि प्रभृतीनि प्रकरणानि सन्ति तेषु अस्य लकारस्य रूपाः न प्रदर्शयिष्यन्ते, अपितु लेटः लकारस्य रूपाणि वैदिक्यां प्रक्रियायां ग्रन्थकारैः प्रदर्शयिष्यन्ते। यथा लिङ्गर्थे लेट् सिब् बहुलं लेटि इतश्च लोपः परस्मैपदेषु लेटो डाटौ सिब् बहुलं णिद् वक्तव्यः इत्यादिभिः सूत्रवार्तिकादिभिः लेटः लकारस्य रूपाणि वैदिक्यां प्रक्रियायां तृतीयाध्याये ग्रन्थकारैः प्रदर्शयिष्यन्ते। तत्र तारिषत् जोषिषत् साविषत् इत्यादीनि उदाहरणानि प्रदर्शयिष्यन्ते। यत्र सिप् विकरणो भवति, इकारस्य तिप्सिप् मिपां लोपो भवति, तत्र एतादृशानि रूपाणि भवन्ति। सिपः विकरणस्य अपि विकल्पः अस्ति, इकारलोपस्य च विकल्पोऽस्ति। अतः यत्र सिप् विकरणो न भवति, यत्र च इकारलोपो न भवति, तत्र अन्यादृशः प्रयोगः भवति। कीदृशः? भवाति, यजाति इत्येतादृशाः प्रयोगास्तत्र भवन्ति। छन्दसि दृष्टानुविधिरस्ति। तत्र ये प्रयोगाः लेटः लकारस्य वेदेषु दृष्टाः सन्ति तेषां प्रयोगाणां सिद्धिः ग्रन्थकारैः करिष्यते। अत्र तु लेटं विहाय अन्येषां नवानां लकाराणां रूपाणि प्रदर्शयिष्यन्ते, परन्तु अत्रापि लकाराणां संख्या 10 भविष्यति एव, यतोहि लिङ्गः द्वैविध्यम् अस्ति। विद्यादिषु अर्थेषु यः लिङ् लकारो भवति स विधिलिङ् इति कथ्यते। आशीषि अर्थे च यः लकारो भवति लिङ् लकारः सः आशीर्लिङ् इति कथ्यते। तयोः रूपवैषम्यम् अस्ति, रूपभेदोऽस्ति। विधिलिङ् लकारः सार्वधातुक लकारः, आशीर्लिङ् लकारः अर्धातुक लकारः अस्ति। अतः लिङ्गः द्वैविध्यात्
अत्रापि लोकेपि लकाराणां संख्या 10 एव भवति। भवतु नाम पंचमो लकारश्छन्दो मात्र गोचरः इति व्याख्यातम्। अग्रे सूत्रमस्ति वर्तमाने लट्। तृतीयाध्याये द्वितीयपादे इदं सूत्रम् अस्ति। पदद्वयम् अत्र वर्तते। वर्तमाने इति सप्तम्येकवचनं, लट् इति प्रथमैकवचनं। धातोः इति सूत्रस्य अधिकारो वर्तते, अतः तस्य पदस्य अनुवृत्तिर्भवति। तो वर्तमाने धातोः लट् इत्येतादृशं वाक्यं संजातम्। वर्तमाने इत्यस्य अन्वयः धात्वर्थ क्रियायां विधातव्यः। यतो हि कालस्य अन्वयः क्रियायां भवति, न तु प्रत्ययार्थे कर्तरि कर्मणि वा भवति। तथा सति अनिष्टप्रयोगापत्तिः स्यात् इति भवन्तः पठिष्यन्ति तेषु तेषु दार्शनिकेषु ग्रन्थेषु। अत्र यदि सविषयः वितन्यते तर्हि अधिकं स्यात्। वर्तमाने अर्थे विद्यमाना, वर्तमाने काले प्रवर्तमाना या क्रिया, तस्याः क्रियायाः वाचको यो धातुः तस्मात् धातोः। धातोः इत्यत्र पंचम्येकवचनं। तस्मात् धातोः लट् इति प्रत्ययसंज्ञकः परो भवति। प्रत्ययः परश्च अनयोरपि सूत्रयोः अधिकारो वर्तते, अतः तयोरपि अनुवृत्तिरस्ति। अतः सूत्रस्य अर्थः संजातः वर्तमानकालिकी या क्रिया, तस्याः क्रियायाः वाचको यो धातुः तस्मात् धातोः परः लट् इति प्रत्ययः भवति। अर्थः भवद्भिः अवगतः? काचित् आशंका तु नास्ति। अतएव वृत्तौ उक्तं वर्तमान क्रिया वृत्तेर धातोर लट् स्यात्। अस्य वाक्यस्य अयमेव अर्थः। वर्तमान कालिकी या क्रिया, तस्याः क्रियायाः वाचको यो धातुः तस्मात् धातोर लट् भवति। अटौ इतौ लटि लकारे अकारः इत्संज्ञकः उपदेशे जनुनासिक इत् इति सूत्रेण, टकारः इत्संज्ञकः हलन्त्यम् इति सूत्रेण। एवमेव अन्येष्वपि लकारेषु लिटि इटौ इतौ, लुटि उटौ इतौ, लृटि ऋटौ इतौ, लोटि ओटौ इतौ, लङि अङौ इतौ, लिङि इङौ इतौ, लुङि उङौ इतौ, लृङि च ऋङौ इतौ। इत्संज्ञकानां लोपो भवति, तस्य लोपः। अतः इत्संज्ञकयोः वर्णयोः लोपे सति सर्वत्र ल इत्येव अवशिष्यते। अतएव सर्वेषां संज्ञा भवति लकारः। लकारपदेन सर्वेषां ग्रहणं, लडादीनां दशानाम् अपि ग्रहणं भवति, जायते। लः कर्मणि च भावे चाकर्मकेभ्यः इत्यत्र लः इति पदेन लडादीनां दशानां ग्रहणं। लस्य इत्यधिकार सूत्रे ल इति पदेन सर्वेषां दशानां लडादीनां ग्रहणं भवति। ल इत्यनेन लडादीनां दशानाम् अपि लकाराणां ग्रहणं। तेषां परस्परं भेदस्तु अनुबन्ध प्रयुक्तः।
अकार टकारानुबंधः अकार टकारानुबंधौ लटः अन्यैः लकारैः सह भेदकः एवं लिटि इकार टकारौ अनुबंधौ तस्य अन्यैः लकारैः सह भेदकः एवमेव सर्वेषु लकारेषु अनुबंध प्रयुक्तः भेदो वर्तते। अनुबंध विनिर्मुक्तस्य तु सर्वस्य एकरूपता वर्तते। अग्रे सूत्रं वर्तते लः कर्मणि च भावे चाकर्मकेभ्यः। इदमपि तृतीयाध्याये चतुर्थपादे सूत्रं वर्तते। अत्र लः कर्मणि च भावे च अकर्मकेभ्यः इत्येतानि षट् पदानि वर्तन्ते। लः इति प्रथमा बहुवचनं ल अनुबंध विनिर्मुक्तस्य ल इत्यस्य प्रथमायां बहुवचने रूपं लः ल लौ लः। लः इति प्रथमा बहुवचनं, कर्मणि इति सप्तम एकवचनं, च इति अव्ययं, भावे सप्तमी सप्तम्याम एकवचनं, च अव्ययम्, अकर्मकेभ्यः पंचमी बहुवचनान्तम् इदं पदम्। लः कर्मणि च इत्यत्र च शब्देन कर्तरि कृत् इति सूत्रात् च इत्यनुकृष्यते। ततः वाक्यं सम्पद्यते लः कर्मणि च कर्तरि च। अस्मिन् सूत्रे वाक्यद्वयं ज्ञातव्यम्। लः कर्मणि च कर्तरि च इति एकं वाक्यम्। धातोः इत्यस्य अधिकारोऽस्ति। लः अर्थात् लकाराः सर्वेपि दश लकाराः भवन्ति। कस्मिन् अर्थे भवन्ति? कर्मणि च अर्थे कर्तरि च अर्थे भवन्ति। कस्मात् भवन्ति? धातोः भवन्ति। धातुर्द्विविधो भवति, सकर्मकश्च अकर्मकश्च। फलभ्यधिकरण व्यापार वाचकत्वं सकर्मकत्वं, फल समानाधिकरण व्यापार वाचकत्वं अकर्मकत्वं भवति। अस्य अर्थः अयं यत् धातोः शक्तिः फले व्यापारे च वर्तते। फल व्यापारयोर्धातुः। धातोः अर्थः फलं व्यापारश्च। तत्र यदा फलम् एकस्मिन् अधिकरणे भवति, व्यापारश्च अन्यस्मिन् अधिकरणे भवति, तदा तौ फलव्यापारौ व्यधिकरणौ भवतः। अवगच्छन्ति नु? फलम् अन्यत्र अस्ति, व्यापारः अन्यत्र अस्ति। तदा किं जातं? फलस्य व्यापारेण सह वैयधिकरण्यं जातम्। भिन्नं भिन्नम् अधिकरणं तयोः अस्ति। यदा फलम् अपि तत्रैव तिष्ठति, व्यापारोऽपि तत्रैव तिष्ठति, एकस्मिन्नेव अधिकरणे तिष्ठतः फलव्यापारौ, तदा तयोः सामानाधिकरण्यं भवति। एकम् एव अधिकरणम् अस्ति, समानम् एव अधिकरणम् अस्ति, ततः तयोः सामानाधिकरण्यं भवति। यत्र धात्वर्थः व्यापारः अन्यस्मिन् अधिकरणे, धात्वर्थः फलम् अन्यस्मिन् अधिकरणे भवति, तत्र स धातुः
सकर्मकः इति कथ्यते। यथा देवदत्तः ओदनं पचति, अत्र पच धातोः अर्थः विक्लित्ति रूपं फलम्। विक्लित्तिं जानन्ति? तण्डुल पाकक्रियायां यदा तण्डुले मृदुता आयाति, एकं तण्डुलम् आदाय यदा मातरः पश्यन्ति मृदु मृदुः जातो न वा, तण्डुले या मृदुता सा विक्लित्तिः। तदर्थम् एव तण्डुलाः पच्यन्ते। तत्र भोजनसौकर्याय मृदुतायाः आनयनार्थम् उत्पादनार्थं पाको भवति। या विक्लित्तिः तण्डुले वर्तते सा धात्वर्थ व्यापारजन्यं फलम् अस्ति। फलं कुत्र अस्ति? तण्डुले। विक्लित्त्यनुकूलो यो व्यापारः स व्यापारः कर्तरि देवदत्ते अस्ति। विविधान् व्यापारान् करोति देवदत्तः। तण्डुलान् आनयति, काष्ठम् आनयति, चुल्लिकां प्रज्वालयति, तत्र पात्रम् आधत्ते, तस्मिन् जलम् आदधाति, निक्षिपति, तत्र तण्डुलानि निक्षिपति, तण्डुलान् निक्षिपति, ततः पाको जायते। तो अनेकेषां व्यापाराणां अनेकासां क्रियाणां समुदायः एको व्यापारः। तो स्वव्यापारः देवदत्ते कर्तरि वर्तते। अतः अत्र फलस्य अधिकरणं पृथक्, व्यापारस्य अधिकरणं पृथक् अस्ति। अतः तयोः वैयधिकरण्यात् अयं पचधातुः सकर्मकः इति कथ्यते। यत्र तु फलं व्यापारश्च उभौ अपि धात्वर्थौ एकस्मिन्नेव अधिकरणे तिष्ठति, स धातुः अकर्मको भवति। यथा भूधातुः अकर्मकः स भवति। अत्र कर्म नास्ति, यतोहि भूधातोः अर्थः सत्तानुकूलो व्यापारः स एकत्रैव कर्तृरूपे अर्थे तिष्ठति। अत्र फलव्यापारयोः उभयोः समानाधिकरण्यम् अस्ति। अतः भूधातुः अकर्मकः इति कथ्यते। द्विविधो धातुः मतः सकर्मकः अकर्मकश्च। केचन सकर्मकाः एव भवन्ति, केचन अकर्मकाः एव भवन्ति, केचन सकर्मकाः अपि अकर्मकाः एव भवन्ति। केचन अकर्मकाः सन्तोपि तत्तदुपसर्गवशात् तेषु तेषु अर्थेषु सकर्मकाः अपि जायन्ते। यथा भूधातुः अकर्मकः, परन्तु अनु इति उपसर्गवशात् अनुभवति इति सकर्मकः। सुखम अनुभवति, दुःखम अनुभवति, सकर्मकः संजातः। तत्र लकाराः धातोः जायन्ते कर्तरि कर्मणि च अर्थे। कस्मात् धातोः कर्तरि कर्मणि च अर्थे जायन्ते? येषां धातूनां कर्माणि सन्ति ते धातवः सकर्मकाः। तेभ्यः सकर्मकेभ्यः एव धातुभ्यः लकाराः कर्मणि च कर्तरि च जायन्ते। अतः फलितं लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः। अयम् अर्थः संजातः एकस्य वाक्यस्य। लः कर्मणि च कर्तरि च इति एकं वाक्यं। तस्य वाक्यस्य अर्थः संजातः लकाराः सकर्मकेभ्यो धातुभ्यः कर्मणि कर्तरि च भवन्ति। कर्मणि अर्थे अपि भवन्ति, कर्तरि अर्थे अपि भवन्ति। विवक्षावशात् वक्तुः यादृशी विवक्षा भवति। यदा वक्ता कर्मणि प्रयोगं वाञ्छति तदा कर्मणि भवन्ति लकाराः। यदा कर्तरि प्रयोगं वाञ्छति
वाञ्छति वक्ता तदा कर्मणि भवन्ति लकाराः कर्तरि च कर्मणि च भवन्ति एकत्रैव उभौ अर्थौ न भवतः कदाचित् लकारस्य अर्थः कर्ता भवति कदाचित् लकारस्य अर्थः कर्म भवति कर्तरि अर्थे अपि लकारो भवति कर्मणि अर्थे अपि लकारो भवति अयम् अर्थः सम्पन्नः कस्मात् धातोः सकर्मकात् धातुः यतो हि अग्रे अकर्मकेभ्यः इति उक्तम् अतः तदपेक्षयापि अत्र सकर्मकत्वम् आगतम् अकर्मकेभ्यस्तु कर्मणि लकाराः भवितुं नार्हन्ति यतो हि तत्र कर्मैव नास्ति अकर्मक धातूनां कर्माणि न भवन्ति अतः अकर्मक धातुभ्यः कर्मणि अर्थे लकाराः न भवितुम् अर्हन्ति ततः सकर्मकेभ्यः धातुभ्यः लकाराः कर्मणि अर्थे अपि भवन्ति कर्तरि अर्थे अपि भवन्ति इति एकस्य वाक्यस्य अर्थः सञ्जातः इदानीं द्वितीयं वाक्यम् अवशिष्यते भावे च अकर्मकेभ्यः अत्रापि च बलेन कर्तरिकृत् इत्यस्मात् स एव कर्तरि इति शब्दः अनुकर्षणीयो भवति भावे च चात् कर्तरि च लकाराः लः इत्यत्रापि योजनीयं लकाराः अकर्मकेभ्यः धातुभ्यः धातुः इति अनुवृत्तमस्ति वचन विपरिणामः कर्तव्यः अकर्मकेभ्यः इत्यनुरोधेन धातुः इत्यत्र एकवचनस्य स्थाने बहुवचनं प्रयोक्तव्यं लकाराः अकर्मकेभ्यो धातुभ्यः भावे च अर्थे भवन्ति कर्तरि च अर्थे भवन्ति एवं च अस्य सूत्रस्य संपूर्णः अर्थः सञ्जातः लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः अकर्मकेभ्यो भावे कर्तरि च एवं च किम् आयातं लकाराः सकर्मकेभ्यः अकर्मकेभ्यश्च सर्वेभ्यो धातुभ्यः कर्तरि अर्थे भवन्ति कर्तरि अर्थे तु सर्वेभ्यो धातुभ्यः भवन्ति किन्तु कर्मणि अर्थे केवलं सकर्मकेभ्यो धातुभ्यो भवन्ति भावे अर्थे च केवलम् अकर्मकेभ्यो धातुभ्यो भवन्ति एवं च लकाराः त्रिषु अर्थेषु भवन्ति अस्मादेव कारणात् त्रीणि वाच्यानि सन्ति यदा लकाराः कर्तरि अर्थे भवन्ति तदा कर्तृवाच्यं जायते यदा लकाराः कर्मणि अर्थे भवन्ति तदा कर्मवाच्यं जायते यदा लकाराः भावे अर्थे भवन्ति तदा भाववाच्यं जायते कर्तृवाच्ये किं भवति कर्तरि लकारः अस्ति लकारेण कर्तार्थः उक्तः अतः तत्र उक्तः कर्ता अस्ति तस्मात् कारणात् तत्र वाक्ये कर्तृवाचके पदे कर्तरि अर्थे तृतीया न भवति कर्तृवाच्ये कर्तरि तृतीया न भवति यद्यपि कर्तरि अर्थे तृतीया विहिता अस्ति कर्तृकरणयोः तृतीया इति सूत्रेण किन्तु तत्र विभक्ति विधायकेषु सर्वेषु सूत्रेषु अनभिहिते इत्यस्य अधिकारः वर्तते अनभिहिते अर्थात् अनुक्ते अनुक्ते कर्तरि तृतीया भवति अनुक्ते करणे तृतीया भवति अनुक्ते कर्मणि द्वितीया भवति सर्वेषु कारकेषु अनुक्ते इति अनुसज्यते तो यत्र कर्ता अनुक्तः भवति तत्र कर्तरि तृतीया भवति यदा कर्तरि अर्थे लकारः आगतः तदा लकारेण स कर्ता अर्थः उक्तः लकारस्य वाच्यः कर्ता उक्तं च कारक प्रकरणे अविधानं च प्रायेण तिङ् कृत् तद्धित समासैः लकारस्य आदेशः तिङ्
लकारेण उक्तः कर्ता अर्थात तिङ उक्तः कर्ता। यदा तिङ कर्ता अर्थः उक्तः तदा तस्मिन् उक्ते कर्तरि तृतीया न भवति अपितु उक्ते तु सर्वत्र कर्मादौ प्रथमैव। उक्ते कर्मणि प्रथमा, उक्ते कर्तरि प्रथमा, उक्ते संप्रदाने प्रथमा, उक्ते अधिकरणे प्रथमा, उक्ते संप्रदाने प्रथमा, उक्ते करणे प्रथमा, सर्वेषु उक्तेषु कारकेषु प्रथमैव भवति। तत्र यत्र कर्तरि लकारः तत्र कर्म अनुक्तं भवति, अतः तस्मिन् अनुक्ते कर्मणि द्वितीया भवति, कर्मणि द्वितीया इति सूत्रेण। अतः कीदृशः वाक्यप्रयोगो जायते? देवदत्तः ओदनं पचति। कर्ता कः अस्ति? देवदत्तः। किन्तु कर्तृवाचकात् देवदत्त शब्दात् कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया नास्ति। कुतो नास्ति? यतो हि स कर्ता अर्थः पचति इत्यत्र तिङ उक्तः अस्ति, अतः तस्मिन् उक्ते कर्तरि प्रथमा भवति। कर्म अनुक्तम् अस्ति, अतः अनुक्ते कर्मणि द्वितीया भवति। देवदत्तः ओदनं पचति। अत्र कर्तृवाच्ये क्रियायां तिङन्ते पदे पुरुषः वचनं च कर्तुः अनुसारं भवति इति भवन्तः अग्रे अत्रैव पठिष्यन्त्येव। यदा लकारः कर्मणि अर्थे आगच्छति तदा लकारेण कर्म अर्थः उक्तः भवति, अतः कर्मणि उक्ते प्रथमा भवति। तदा कर्ता अनुक्तः भवति, अतः अनुक्ते कर्तरि तृतीया भवति। तदा कर्मवाच्यं जायते, कर्मवाच्ये वाक्य प्रयोगो भवति देवदत्तेन ओदनः पच्यते। कर्मणि लकारे पच्यते इत्येतादृशं रूपं संजायते। ये धातवः अकर्मकाः भवन्ति तेभ्यः धातुभ्यः भावे लकाराः आगच्छन्ति। अत्र अकर्मक पदेन ते सर्वे धातवः ग्रहीतव्याः, येषां वाक्ये कर्म प्रयोगो नास्ति। यद्यपि पच धातुः सकर्मकः, किन्तु यदि वाक्ये कर्म प्रयोगो न विधीयते तर्हि कर्मभावे सोऽपि अकर्मकः इति मन्यते, अतः तस्मात् भावे लकारः आगच्छति। देवदत्तेन पच्यते इत्ययं प्रयोगो भवति। येषां कर्म न संभवति ते तु अकर्मकाः सन्त्येव, परन्तु अत्र सूत्रे अकर्मक पदेन तेपि ग्राह्याः येषां कर्म विवक्षितं नास्ति। अकर्मकेभ्यो धातुभ्यः भावे लकाराः आगच्छन्ति। भावे लकारे सति तिङन्ते पदे केवलं प्रथम पुरुषैक वचनम् एव साधुत्वार्थम् आगच्छति। तत्र अन्य वचनानि अन्य पुरुषाश्च न आगच्छन्ति, नोत्पद्यन्ते। देवदत्तेन पच्यते, देवदत्ताभ्यां पच्यते, देवदत्तैः पच्यते, त्वया पच्यते, युवाभ्यां पच्यते, युष्माभिः पच्यते, मया पच्यते, आवाभ्यां पच्यते, अस्माभिः पच्यते। केवलं प्रथम पुरुषैक वचनमेव। कर्मणि लकारे कर्मानुसारं तिङन्ते पदे पुरुष वचने भवतः। देवदत्तेन ओदनः पच्यते, देवदत्तेन ओदनौ पच्येते। इत्यपि द्वयोः तट्टलयोः भागो न भवति, नापि एकस्य तापि उदाहरणं। देवदत्तेन ओदनाः पच्यन्ते, एवं प्रकारेण प्रयोगो भवति। अरि अस्य सूत्रस्य अर्थः सम्यक्तया अवगतः। लकर्मणि च भावे च कर्मकेभ्यः वाक्यद्वयं संजातं। प्रथमस्य वाक्यस्य अर्थः लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः। द्वितीयस्य वाक्यस्य अर्थः लकाराः अकर्मकेभ्यो धातुभ्यः भावे कर्तरि च स्युः। एवं च अयम् अर्थः निष्पन्नः यत्
लकाराः सर्वेभ्योऽपि धातुभ्यः कर्तरि भवन्ति, सकर्मकेभ्यो धातुभ्यः कर्मणि भवन्ति, अकर्मकेभ्यश्च धातुभ्यः भावे भवन्ति। लस्य अधिकारोऽयम्, अधिकार सूत्रम् इदं वर्तते। लस्य उच्चारणार्थः अकारः अस्ति लकारेण सह, उच्चारणार्थेन अकारेण ल इति अकारान्तः शब्दः संजातः, तस्य षष्ठी एकवचने प्रयोगः लस्य। लस्य अर्थात् लकाराणां स्थाने लडादीनां सर्वेषामपि लकाराणां स्थाने आदेशाः भवन्ति। के आदेशाः भवन्ति? तिप् तस् जी सिप् थस् थ मिप् भस् मस् ता ताङ् झ था सा थाङ् ध्व मिड् वै महिङ्। अत्र अष्टादश प्रत्ययाः सन्ति, तेषां सर्वेषां समाहारद्वन्द्वः अस्ति। तिप् च तश्च झी च सिप् च थश्च थश्च थ च मिप् च वश्च मश्च त च आतां च झ च थाश्च आथां च ध्वं च इट् च वहि च महिं च एतेषां समाहारः। तिप्तजि सिप्तस्त मिबस्मस्तातां झ थाशाथां ध्व मिट् वहि महिं। लस्य इति सूत्रस्य अनुवृत्तिः वर्तते। लस्य इति षष्ठी स्थाने वर्तते। षष्ठी स्थाने योगा अनिर्धारित संबंध विशेषाया षष्ठी सा स्थाने योगा बोध्या। तो लस्य अर्थात लस्य स्थाने लकाराणां स्थाने तिवादयः अष्टादश आदेशाः भवन्ति। सर्वेषामपि लकाराणां लटः लकारस्य स्थाने तिवादयः अष्टादश आदेशाः भवन्ति, एवं लिटः स्थाने अष्टादश आदेशाः भवन्ति, एवं लुटः एवं लट सर्वेषां लकाराणां स्थाने अष्टादश आदेशाः स्युः। वयम् अर्थः। तस् वस् मस् इत्यादेः षकारस्य रुत्वं कथं न भवति इति यदि कोऽपि पृच्छेत् तदर्थम् अस्माभिः विग्रह काले विभक्तिः न प्रयुक्ता। तिप् च तश्च झी च झिश्च इति नोक्तम्। झी च अर्थात् विभक्ति रहितानां तिवादीनां यानि अनुकरणानि तिवादीनि तेषाम् अत्र समाहारद्वन्द्वो वर्तते। अतः पदत्वाभावात् अत्र पदान्तत्वाभावात् अत्र तशादिषु सकारस्य रुत्वं न भवति, एवमेव जस्त्वादिकम् अपि न भवति। लकारस्य स्थाने तिवादयः अष्टादश आदेशाः भवन्ति, परन्तु किम् एते अष्टादश आदेशाः एकस्य लकारस्य स्थाने सकृत् भवितुम् अर्हन्ति, एकदैव भवितुम् अर्हन्ति। एकस्य स्थाने तु एक एव आदेशः स्यात्, द्वौ अपि आदेशौ न भवतः। किं तर्हि अष्टादश आदेशाः स्युः? नैव भवितुं शक्नुवन्ति। अतः कदा लकारस्य स्थाने कः आदेशः इति व्यवस्था विधेया। सा व्यवस्था शास्त्रकारैः विधीयते। कथं विधीयते? प्रथमम् अष्टादशानां प्रत्ययानां द्वौ विभागौ विहितौ। नवानां तिवादीनाम् एको विभागः, नवानां तादीनाम् अपरो विभागः। प्रथमस्य विभागस्य परस्मैपद संज्ञा विहिता, द्वितीयस्य विभागस्य च आत्मनेपद संज्ञा विहिता। तत्र सूत्रं वर्तते लः परस्मैपदम्। लः इत्यत्र षष्ठ्येकवचनम्।
अत्र उच्चारणार्थः अकारः नास्ति, ल इति व्यञ्जनमात्रात् षष्ठी एकवचने रूपम् अस्ति लः। लस्य इत्यत्र तु उच्चारणार्थः अकारः वर्तते, अतः अकारान्तस्य ल इति शब्दस्य रूपं लस्य इति वर्तते षष्ठी एकवचने। अत्र ल इति लकार व्यञ्जनमात्रं तस्य प्रथमा बहुवचने रूपम् अस्ति, षष्ठी एकवचने रूपम् अस्ति लः इति। अत्रापि स्थाने षष्ठी वर्तते, अतः स्थान षष्ठ्या आदेशाः आक्षिप्यन्ते। लः अर्थात लस्य स्थाने ये आदेशाः, के आदेशाः तिवादयः, लस्य स्थाने ये तिवादयः आदेशाः उक्ताः, ते परस्मैपदम् परस्मैपद संज्ञकाः भवन्ति। तेषां सर्वेषां प्रत्ययानाम् एका संज्ञा विहिता का परस्मैपद संज्ञा। लकारस्य स्थाने ये तिवादयः अष्टादश आदेशाः विहिताः, तेषां सर्वेषाम् आदेशानां परस्मैपद संज्ञा विहिता। अयम् उत्सर्गः। अस्य उत्सर्गस्य अस्याः परस्मैपद संज्ञायाः अपवादः अस्ति। अग्रिमा संज्ञा आत्मनेपद संज्ञा, तदर्थं सूत्रं वर्तते तङानाव आत्मनेपदम्। तङानौ आत्मनेपदं, तङानौ इति प्रथमा द्विवचनं, तञ्च आनश्च तङानौ इतरेतरयोगद्वन्द्वः। तङानौ इति उद्देश्यम्, आत्मनेपदम् इति विधेयम्। तङानौ उद्दिश्य आत्मनेपद संज्ञा अनेन सूत्रेण विहिता। अर्थात अस्य सूत्रस्य अर्थः जायते तंग, तंग अयं प्रत्याहारः। कथं? महिङः ङकारेण इत्संज्ञकेन सह आदिः त आतां झ इत्यत्र विद्यमानः त शब्दः द्वयोः योगे तंग इति संज्ञा प्रत्याहारो भवति। तेन मध्यगामिनां आताम् इत्यादीनाम् स्वस्य आदेः त शब्दस्य च ग्रहणं भवति। अतः त आतां झ थास् आतां द्वम् इड् वहि महिं। एतेषां नवानां प्रत्ययानां किंच आन शब्देन शानच कानचौ प्रत्ययो गृह्यते। लटः शत्रिशान चाव प्रथमा समानाधिकरणे इति सूत्रेण लटः स्थाने शानच प्रत्ययो विधीयते, तत्र अनुबंध लोपे आन इति अवशिष्यते। छंदसि लिट् लिटः कानज वा इति सूत्रेण लिटः स्थाने कानच आदेशो विधीयते, तत्रापि अनुबंध लोपे आन इत्येव अवशिष्यते। उभयोः आन इति शब्देन ग्रहणम्। शानचः कानचश्च उभयोः प्रत्यययोः आन शब्देन ग्रहणम् अस्ति। अतः उक्तं शानच कानचौ च एतत् संज्ञाः स्युः आत्मनेपद संज्ञकाः स्युः। पूर्व संज्ञा अपवादः परस्मैपद संज्ञां बाधित्वा अपवाद रूपेण। पूर्व सूत्रेण लः परस्मैपदम् इत्यनेन लादेशानां सर्वेषां प्रत्ययानाम् अत्रोक्तानाम् अष्टादशानाम् अन्यत्र च उक्तानां शत्रिशानजादीनां शत्री शानच कानच क्वशु क्वशुश्च इति सूत्रेण क्वशुः आदेशो भवति लिटः स्थाने। तेषां सर्वेषां लादेशानां सामान्य रूपेण परस्मैपद संज्ञा विहिता। तां संज्ञां बाधित्वा तङानावात्मनेपदम् अनेन सूत्रेण तङादीनां नवानां शानचः कानचश्च एकादशानां प्रत्ययानाम् आत्मनेपद संज्ञा कृता। तदनन्तरम् अवशिष्टाः ये तिवादयः नव प्रत्ययाः शत्री प्रत्ययः क्वशु प्रत्ययश्च ते एकादश प्रत्ययाः भवन्ति परस्मैपद संज्ञकाः। एवं च परस्मैपद संज्ञक
आत्मनेपद संज्ञक प्रत्यय विभागः कृतः। ये धातवः परस्मैपद संज्ञकाः तेभ्यः धातुभ्यः परस्मैपद संज्ञक प्रत्यय विधानम् प्रत्यय द्वारा ही धातवः अपि परस्मैपद पदाः आत्मनेपदाः परस्मै पदरूपाः आत्मनेपदरूपाः परस्मैपद संज्ञा प्रत्ययानां वर्तते लादेशानां वर्तते। येभ्यः धातुभ्यः परस्मैपद संज्ञकाः प्रत्ययाः ते धातवः अपि व्यवह्रियन्ते परस्मैपदिनः। येभ्यः धातुभ्यः आत्मनेपद संज्ञकाः प्रत्ययाः ते धातवोऽपि व्यवह्रियन्ते आत्मनेपद संज्ञकाः। परस्मैपदिभ्यो धातुभ्यः परस्मैपद संज्ञकाः प्रत्ययाः भवन्ति। तिवादयः नव शानच् प्रत्ययः कोषु प्रत्ययश्च। ये धातवः आत्मनेपद संज्ञकाः तेभ्यः धातुभ्यः आत्मनेपद संज्ञकाः प्रत्ययाः तादयो नव शानच् कानच्च एतौ प्रत्ययौ भवतः। इदानीम् एकस्मात् धातोः विहितस्य लस्य स्थाने एकस्मिन् काले अष्टादश प्रत्ययाः न भविष्यन्ति अपितु कदाचित् परस्मैपद संज्ञकाः नव प्रत्ययाः कदाचिच्च आत्मनेपद संज्ञकाः नव प्रत्ययाः प्राप्स्यन्ति। परन्तु नवानाम् अपि प्रत्ययानां सकृत् विधानं न संभवति। अतः तत्रापि अग्रे अग्रे विभागः कथयिष्यते। अद्य अत्रैव विरामो विधेयः। अग्रिमे दिवसे अग्रिमः पाठो भविष्यति। पुनश्च श्रोतारः अनुरुध्यन्ते यत् यदि भवन्तः पाठं शृण्वन्ति तर्हि भवद्भिः यदि काश्चित् विसङ्गतयः अत्र अनुभूयन्ते तर्हि तद्विषये सूचना अवश्यं देया परामर्शश्च अवश्यं देयः। स्वाभिः टिप्पणीभिः अनुग्राह्यः अयं जनः भवद्भिः। ओम शांति शांति शांति।